नमः। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिश्चेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभिप्रियवतु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां हृदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ गणनाथ सरस्वती रविशुक्रबृहस्पति पञ्चैतां संस्मरे नित्यं वेदवाणीं प्रवर्तये। ॐ अथ अथर्ववेदस्य पापमोचनसूक्तम्। ॐ अग्नेर्मन्वे प्रथमस्य प्रचेतसः पाञ्चादन्यस्य बहुधाय विन्धते दिशो विषप्रविशिवां स्वामी महेशनो मुञ्चन्त्वं हासः यथा हव्यं वहासि जातवेदो यथा यज्ञं कल्पया यासि प्रजानन् देवा एवा देवेभ्यः सुमतिर्न आवाहसनो मुञ्चन्त्वं हासः यामन्यामन्नोपायुक्तं बहिष्ठं कर्मन्नाभागम् अग्निमीडे रक्षोहणं यज्ञवृधं श्रुताहूतं सनो मुञ्चन्त्वं हासः सुजातं जातवेदसमग्निं वैश्वानरं विभुं हव्यवाहं हवामहे सनो मुञ्चन्त्वं हासः येन ऋषायो बलमद्यो तयन्युजो येनासूराणा मयूवन्तमायाः येनाग्निना पणिनिन्द्रो जिगाय सनो मुञ्चन्त्वं हासः येन देवा अमृतामन्वविन्दन्यो नौषाधीर्मधुमतीरकृण्वन् येन देवास्वराभरन् संसनो मुञ्चन्त्वं हासः यस्येदं प्रदिशि यद्विरोचते तज्जातं जानितव्यं च केवलम् स्तौम्यग्निं नाथितोजो हविभिषणो मुञ्चन्त्वं हासः इन्द्रस्य मन्महे सस्वरितस्य मन्महे वृत्रघ्नस्तोमा उपामेम आगुः यो दासु सस्सुकृतो हवमेति सनो मुञ्चन्त्वं हासः य उग्रीणामुग्रबाहुर्युर्यो दानवानां बलमरुरोज येन जिताः सिन्धवो येन गावः सनो मुञ्चन्त्वं हासः यर्षसृणिप्रो वृषभस्वर्विधि यस्मै ग्रावाणः प्रवदन्ति नृम्णम् यस्याध्वरः सप्तहोतामधिष्ठः सनो मुञ्चन्त्वं हासः यस्यावसा ऋषभासायक्षुणो तस्मै मीयन्ते स्वरावस्वर्विदे यस्मै शुक्रः पवते ब्रह्मा संवितः सनो मुञ्चन्त्वं हासः यस्य पुष्टिं सोमिनः कामयन्ते यं हवन्त इषुमन्तं गविष्टौ यस्मिन्नरकस्य श्रिये यस्मिन्नोजः सनो मुञ्चन्त्वं हासः यः प्रथमः कर्मकृत्याय यज्ञेस्य वीर्यं प्रथमस्यानो बुद्धम् यो नोद्यातो वज्रो व्यायताभिं सनो मुञ्चन्त्वं हासः यस्सङ्ग्रामान्मयति संयुधे वशी यः पुष्टानि संसृजति द्वयानि
स्तौमिन्द्रं नाथितोजो हवीभिषणो मुञ्चन्त्वं हासः हरिः ॐ